श्री गुरुभ्यो नमः। ॐ श्री गुरुभ्यो नमः। ॐ श्री कृष्णाय परमात्मने नमः। ॐ श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः अथ तृतीयोऽध्यायः कर्मयोगः। कर्मयोगः। Now chapter 3, 12th verse. Okay, let us practice. When I say something, just repeat after me 3 times. Okay, likewise you practice. Ishtan इष्टान् bhogan, भोगान् ishtan bhogan hi wo devaha. इष्टान् भोगान् हि वो देवाः Ishtan bhogan hi wo devaha. इष्टान् भोगान् हि वो देवाः Okay, hi wo devaha. हि वो देवाः Very good. Ishtan bhogan hi वो देवाः. इष्टान् भोगान् हि वो देवाः वो इष्टान् देवाः. They is very light. Okay. Okay, ma'am. Ishtan, ishta also it is very light. Ishtan bhogan hi de hi o devaha. Okay. Ishtan bhogan hi wo devaha. इष्टान् भोगान् हि वो देवाः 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 दास्यन्ते दास्यन्ते यज्ञ यज्ञ भाविताः. भाविताः दास्यन्ते यज्ञ भाविताः. दास्यन्ते यज्ञ भाविताः दास्यन्ते यज्ञ भाविताः. दास्यन्ते यज्ञ भाविताः दास्यन्ते यज्ञ भाविताः. 3 times. दास्यन्ते यज्ञ भाविताः दास्यन्ते यज्ञ भाविताः दास्यन्ते यज्ञ भाविताः Very good. इष्टान् भोगान् हि वो देवाः. इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञ भाविताः. दास्यन्ते यज्ञ भाविताः इष्टान् भोगान् हि वो देवाः. दास्यन्ते यज्ञ भाविताः. इष्टान् भोगान् हि वो देवाः. दास्यन्ते यज्ञ भाविताः. इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञ भाविताः इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञ भाविताः इष्टान् भोगान् वो देवाः दास्यन्ते यज्ञ भाविताः तैर्दत्तान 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 प्रदायैभ्यः. प्रदा प्रदा प्रदायैभ्यः. प्रदा प्रदायैभ्योः भ्योः not. See, either you are saying bhyo or bhyah. Okay, you can practice it.
Bhyaha. Bhyaha. Taidattanapradayabhyaha. See, you make corrections like that. Okay. Okay, When ma'am. you are continuously reciting, then that bhyo also you can use. No problem. Nothing is a problem. But bhyaha you read. Okay. That is the thing. Okay. Taidattanapradayabhyaha. तैर्दत्तानप्रदायैभ्यः तदा तैर् तैर्दत्तानप्रदायैभ्यः तैर्दत्तानप्रदायैभ्यः तद यैभ्यः यैभ्यः दायैभ्यः प्रदायैभ्यः तैर्दत्तानप्रदायैभ्यः तैर्दत्तानप्रदायैभ्यः Finish that. तैर्दत्तानप्रदायैभ्यः तैर्दत्तानप्रदायैभ्यः Very good. यो भुङ्क्ते यो भुङ्क्ते यो भुङ्क्ते यो भुङ्क्ते स्तेन एव सः तेन एव सः यो भुङ्क्ते स्तेन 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 एव सः 3 times. यो भुङ्क्ते स्तेन एव सः यो भुङ्क्ते स्तेन एव सः यो भुङ्क्ते स्तेन एव सः तैर्दत्तानप्रदायैभ्यः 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 यो भुङ्क्ते स्तेन एव सः Now combined you read 3 times. तैर्दत्तानप्रदायैभ्यः यो भुङ्क्ते स्तेन एव सः 3 times. तैर्दत्तानप्रदायैभ्यः यो भुङ्क्ते स्तेन एव सः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्ते स्तेन एव सः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्ते स्तेन एव सः Together that combined one we read. Okay, we recite. इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्ते स्तेन एव सः इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्ते स्तेन एव सः 2 times more. इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्ते स्तेन एव सः इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्ते स्तेन एव सः यो भुङ्क्ते स्तेन एव सः. Once again you tell that line. यो भुङ्क्ते स्तेन एव सः यो भुङ्क्ते. See, that is slight dirgham is there, no? That you should not miss. Yo bhunkte stena eva saha. यो भुङ्क्ते स्तेन एव सः Very good. Okay, one more last time. Will you tell? इष्टान् भोगान् हि वो देवाः
दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः One more time. इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः One more time. इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः Very good. Hari Om. Tat Sat.